श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 20 सर्गः। ततो निविष्टां ध्वजिनीं सुग्रीवेणाभिपालितां ददर्श राक्षसोऽभ्येत्य शार्दूलो नाम वीर्यवान्। चारो राक्षसराजस्य रावणस्य दुरात्मनः तां दृष्ट्वा सर्वतो व्यग्रं प्रतिगम्य स राक्षसः प्रविश्य लङ्कां वेगेन रावणं वाक्यमब्रवीत्। एष वानररुक्षौघः लङ्कां समभिवर्तते अगाधश्चाप्रमेयश्च द्वितीय इव सागरः। पुत्रौ दशरथस्येमौ भ्रातरौ रामलक्ष्मणौ उत्तमायुधसम्पन्नौ सीतायाः पदमागतौ। एतौ सागरमासाद्य सन्निविष्टौ महाद्युति बलम् आकाशमावृत्य सर्वतो 10 योजनम्। तत्त्वभूतं महाराज क्षिप्रं वेदितुमर्हसि तव दूता महाराज क्षिप्रमर्हन्त्यवेक्षितुम्। उपप्रदानं सान्त्वं वा भेदो वात्र प्रयुज्यताम्। शार्दूलस्य वचः श्रुत्वा रावणो राक्षसेश्वरः उवाच सहसा व्यग्रः सम्प्रधार्यार्थमात्मनः। शुकं नाम तदा रक्षः वाक्यम् अर्थविदां वरम्। सुग्रीवं ब्रूहि गत्वा त्वं राजानं वचनान्मम यथा सन्देशमक्लीबं श्लक्ष्णया परया गिरा। त्वं वै महाराजकुलप्रसूतः महाबलश्चर्षरजः सुतश्च न कश्चिदर्थस्तव नास्त्यनर्थः। तथा हि मे भ्रातृसमो हरीश। अहं यद्यहरं भार्यां राजपुत्रस्य धीमतः किं तत्र तव सुग्रीव किष्किन्धां प्रतिगम्यताम्। न हीयं हरिभिः लङ्का शक्या प्राप्तुं कथञ्चन देवैरपि स गन्धर्वैः किं पुनः नरवानरैः। स तथा राक्षसेन्द्रेण सन्दिष्टो रजनीचरः शुको विहङ्गमो भूत्वा तूर्णमाप्लुत्य चाम्बरम्। स गत्वा दूरमध्वानम् उपर्युपरि सागरम् संस्थितो ह्यम्बरे वाक्यम् सुग्रीवम् इदमब्रवीत्। सर्वमुक्तं यथादिष्टं रावणेन दुरात्मना तं प्रापयन्तं वचनं तूर्णमाप्लुत्य वानराः प्रापद्यन्त दिवं क्षिप्रं लोप्तुं हन्तुं च मुष्टिभिः। सतैः प्लवङ्गैः प्रसभं निगृहीतो निशाचरः
गगनाद्भूतले चाशु परिगृह्य निपातितः वानरैः पीड्यमानस्तु शुको वचनमब्रवीत् न दूतान् घ्नन्ति काकुत्स्थ वार्यन्तां साधु वानराः यस्तु हित्वा मतं भर्तुः स्वमतं सम्प्रभाषते अनुक्तवादी दूतः सन् स दूतो वधमर्हति शुकस्य वचनं श्रुत्वा रामस्तु परिदेवितम् उवाच मा वधिष्ठेति घ्नतः शाखामृगर्षभान् स च पत्रलघुर्भूत्वा हरिभिर्दर्शिते भये अन्तरिक्षस्थितो भूत्वा पुनर्वचनमब्रवीत् सुग्रीव सत्त्वसम्पन्ना महाबलपराक्रमा किं मया खलु वक्तव्यः रावणो लोकरावणः स एव मुक्तः प्लवगाधिपस्तदा प्लवङ्गमानां वृषभो महाबलः उवाच वाक्यं रजनीचरस्य चारं शुकं तूर्णमदीनसत्त्वः न मेऽसि मित्रं न तथानुकम्प्यः न चोपकर्तासि न मे प्रियोऽसि अरिश्च रामस्य सहानुबन्धः न मेऽसि वालीववधार्हवध्यः निहन्म्यहं त्वां ससुतं सबन्धुं सज्ञातिवर्गं रजनीचरेश लङ्कां च सर्वां महता बलेन क्षिप्रं करिष्यामि समेत्य भस्मा न मोक्ष्यसे रावणराघवस्य सुरैः सहेन्द्रैरपि मूढा गुप्तः अन्तर्हितः सूर्यपथं गतो वा तथैव पाताळमनुप्रविष्टः गिरीशपादाम्बुजसङ्गतो वा हतोऽसि रामेण सहानुजस्त्वम् तस्य ते त्रिषु लोकेषु न पिशाचं न राक्षसं त्रातारम् अनुपश्यामि न गन्धर्वं न चासुरम् अवधीर्यज्जरावृद्धम् अक्षमं किं जटायुषं किं नु ते रामसान्निध्ये सकाशे लक्ष्मणस्य वा हृता सीता विशालाक्षी यां त्वं गृह्य न बुध्यसे महाबलं महात्मानं दुर्धर्षम् अमरैरपि न बुध्यसे रघुश्रेष्ठं यस्ते प्राणान् हरिष्यति ततो ब्रवीद्वालिसुतस्त्वङ्गदो हरिसत्तमः नायं दूतो महाराज चारिकः प्रतिभाति मे तुलितं हि बलं सर्वम् अनेनात्रैव तिष्ठता गृह्यतां मागमल्लङ्कां ये तद्धि मम रोचते ततो राज्ञा समादिष्टाः समुत्प्लुत्य वलीमुखाः जगृहुश्च बबन्धुश्च विलपन्तम् अनाथवत् शुकस्तु वानरैश्चण्डैः तत्र तैः सम्प्रपीडितः
व्याक्रोशतमहात्मानं रामं दशरथात्मजम् लुप्येते मे बलात् पक्षौ भिद्येते च तथाक्षिणी यां च रात्रिं मरिष्यामि जाये रात्रिं च यामहम् एतस्मिन्नन्तरे काले यन्मया ह्यशुभं कृतम् सर्वं तदुपपद्येथाः जह्यां चेद्यदि जीवितम् नाघातयत् तदा रामः श्रुत्वा तत्परिदेवनम् वानरान् अब्रवीद् रामः मुच्यतां दूत आगतः। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 20 सर्गः।